ओम श्री गणेशाय नमः। अथ श्री सूर्यकवचम्। श्री सूर्य उवाच सांब सांब महाबाहो शृणु मे कवचं शुभम्। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम्। यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितम्। यद्रित्वा च महादेवो गणानामधिपो भवेत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम्। सूर्यो व्यानयद्वन्द्वमादित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः। दूरादेव पलायन्ते तस्य संकीर्तनादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमेः। रविवारे च साङ्क्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे। शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम्। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीलक्ष्मीनारायणस्तोत्रम्। चक्रं विद्यावरघटगदादर्पणं पदमयुगमं। दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभम्। गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः। एकीभूतं वपुरवतुवः पीतकौशेयकान्तं। शङ्खचक्रगदापदमं कुम्भादर्शाब्जपुस्तकं। विभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ। चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ। लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां
नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां संपत् सुखानंद विधायकाभ्यां भक्तावनाना रत दीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पंच विंशावतारां सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिविराट् भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्ज गदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अंघ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतम्। श्री सत्यनारायणाष्टकम् आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोवे प्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गंगा शुभा शोभते राजते सारमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्याश्च तं सत्यनारायणं विष्णुमीशं भजे संकटे संगरेयं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेद्यत् प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन चाब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं
विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभम् त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्रित्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द्वमादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमेः रविवारे च साङ्क्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीलक्ष्मीनारायणस्तोत्रम् चक्रं विद्यावरघटगदादर्पणं पदमयुगमं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापदमं कुम्भादर्शाब्जपुस्तकं
विव्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनाना रतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारां सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्ज गदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतम्। श्री सत्यनारायणाष्टकम् आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोवे प्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गंगा शुभा शोभते राजते सारमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्याश्च तं सत्यनारायणं विष्णुमीशं भजे संकटे संगरेयं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेद्यत् प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणः साधुवैश्यश्च तुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं
विष्णुमीशं भजे। येन चाब्रह्मबाल तृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभम् त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितम् यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम् सूर्यो व्यानयद्वन्द्वमादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यम् आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि ऊर्जपत्रे समालिख्य रोचना गुरुकुमकुमेः रविवारे च साङ्क्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीलक्ष्मीनारायणस्तोत्रम् चक्रं विद्यावरघटगदादर्पणं पदमयुगमं दोर्भिर्बिभ्रत्सुरुचिरतनुं
मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्मं कुम्भादर्शाब्जपुस्तकं विव्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनाना रतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारां सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्ज गदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतम्। श्री सत्यनारायणाष्टकम् आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोवे प्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गंगा शुभा शोभते राजते सारमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्याश्च तं सत्यनारायणं विष्णुमीशं भजे संकटे संगरेयं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेद्यत् प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं
विष्णुमीशं भजे ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन चाब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धित्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द्वमादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यम् आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि ऊर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमेः रविवारे च साङ्क्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं
सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीलक्ष्मीनारायण स्तोत्र। चक्रं विद्यावरघटगदादर्पणं पदमयुगमं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापदमं कुम्भादर्शाब्जपुस्तकं विभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनाना रतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। दृष्टोपकारे गुरुतां च पञ्च विंशावतारां सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। भक्तव्रजाघोगविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्ज गदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां। इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतम्। श्री सत्यनारायणाष्टकम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोवे प्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गंगा शुभा शोभते राजते सारमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे। संकटे संगरेयं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेद्यत् प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे।
वाञ्छितं दुर्लभं यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधु वैश्यश्च तुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन चाब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानिव शुष्काणि सर्वाणि वै। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धित्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द्व मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुङ्कुमेः रविवारे च साङ्क्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमध्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः
इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीलक्ष्मीनारायणस्तोत्रम् चक्रं विद्यावरघटगदादर्पणं पदमयुगमं दोर्भिर्बिभ्रत्सुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापदमं कुम्भादर्शाब्जपुस्तकं विभ्रतं मेघचपलं वर्णं लक्ष्मीहरिं भजे। विद्युत्प्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोकोद्भवस्थे मलयेश्वराभ्यां शोकोरुदीनस्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत्सुखानन्दविधायकाभ्यां भक्तावनाना रतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारां सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्यादिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःखस्थितिदारकाभ्यां दययैव दूरीकृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघोघविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुरधराभ्यां पदमारिशङ्खाब्ज गदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतीभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतम्। श्री सत्यनारायणाष्टकम् आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोवे प्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गंगा शुभा शोभते राजते सारमा यस्य वामे सदा
यः प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे संकटे संगरेयं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेद्यत् प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणः साधुवैश्यश्च तुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन चाब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानि व शुष्काणि सर्वाणि वै।